ध्याये नित्यम् गणेशम् परमगुणयुतम् ध्यानसंस्थम् त्रिनेत्रम् एकम् देवम् त्वनेकम् परमरुचियुतम् देवदेव प्रसन्नम् शुण्डादण्डाढ्यागण्डोद्गलितमदजलो लोलमत्तालिजालम् श्रीमन्तम् विघ्नराजम् सकलशुभकरम् श्रीगणेशम् नमामि। ॐ गणेश्वरो गणाध्यक्षो गणाराध्यो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः गणमूर्तिर्गणपतिर्गणत्राता गणञ्जयः गणनाथ गणक्रीडो गणदेवो गणाधिपः गणज्येष्ठो गणश्रेयो गणप्रेष्ठो गणाधिराट् गणराड्गणगोप्ताथ गणाङ्गो गणदैवतम् गणबन्धुर्गणसुहृद्गणसुहृद्गणप्रथः गणप्रियसखश्रश्वद्गणप्रियसुहृत्तथा गणप्रियरतो नित्यम् गणप्रीतिविवर्धनः गणमण्डलमध्यस्थो गणकेलीपरायणः गणाग्रणीर्गणेशानो गणगीतो गणोच्छ्रयः गण्यो गणहितो गर्जद्गणसेनो गणोद्धतः गणभीतिप्रमथनो गणभीत्यपहारकः गणनाथो गणप्रौढो गणभर्ता गणप्रभुः गणसेनो गणचरो गणप्राज्ञो गणैकराट् गणाग्र्यो गणनामा च गणपालनतत्परः गणचिद्गणगर्भस्थो गणप्रवणमानसः गणगर्वपरिहर्ता गणो गणनमस्कृतः गणाचिदाङ्घ्रियुगलो गणरक्षणकृत्सदा गणध्यातो गणगुरुर्गणप्रणयतत्परः गणागणपरित्राता गणाधिहरणोद्धुरः गणसेतुर्गणनुतो गणकेतुर्गणाग्रगः गणहेतुर्गणग्राही गणानुग्रहकारकः गणागणानुग्रहभोर्गणागणवरप्रदः गणस्तुतो गणप्राणो गणसर्वस्वदायकः गणवल्लभमूर्तिश्च गणभूतिर्गणेश्वरः गणसौख्यप्रदाता च गणदुःखप्रणाशनः गणप्रथितनामा च गणाभीष्टकरः सदा गणमान्यो गणख्यातो गणवीतो गणोत्कटः गणपालो गणवरो गणगौरवदायकः गणगर्जितसन्तुष्टो गणस्वच्छन्दकः सदा गणराजो गणश्रीदो गणाभयकरः क्षणा गणमूर्त्याभिषिक्तश्च गणसैन्यपुरःसरः गुणातीतो गुणमयो गुणत्रयविभागकृत गुणे गुणाकृतिधरो गुणशाली गुणप्रियः गुणपूर्णो गुणाम्भोधिर्गुणभाद्गुणदोरगः गुणागुणवपुर्गौणशरीरो गुणमण्डितः गुणस्रष्टा गुणेशानो गुणेशोऽथ गुणेश्वरः गुणसृष्टा जगत्सङ्घो गुणसङ्घो गुणैकराट् गुणप्रविष्टो गुणभोर्गुणीकृतचराचरः गुणप्रवणसन्तुष्टो गुणहीनपराङ्मुखः गुणैकभोर्गुणश्रेष्ठो गुणज्येष्ठो गुणप्रभुः गुणज्ञो गुणसम्पूज्यो गुणैकसदनम् सदा गुणप्रणयवान् गौणप्रकृतिर्गुणभाजनम् गुणिप्रणतपादाब्जो गुणिगीतो गुणोज्ज्वलः गुणवान् गुणसम्पन्नो गुणानन्दितमानसः गुणसञ्चारचतुरो गुणसञ्चयसुन्दरः गुणगौरो गुणाधारो गुणसंवृतचेतनः गुणकृद्गुणभृन्नित्यम् गुणाग्र्यो गुणपारदृक् गुणप्रचारी गुणयुतद्गुणा गुणविवेककृत गुणाकरो गुणकरो गुणप्रवणवर्धनः गुणगूढचरो गौणसर्वसंसारचेष्टितः गुणदक्षिणसौहर्दो गुणलक्षणतत्त्ववित् गुणहारी गुणकलो गुणसङ्घसखः सदा गुणसंस्कृतसंसारो गुणतत्त्वविवेचकः गुणगर्वधरो गौणसुखदुःखोदयो गुणः गुणाधीशो गुणालयो गुणवीक्षणलालसः गुणगौरवदाता च गुणदाता गुणप्रदः गुणकृद्गुणसम्बन्धो गुणभृद्गुणबन्धनः गुणहृद्यो गुणस्थायी गुणदायी गुणोत्कटः गुणचक्रधरो गौणावतारो गुणबान्धवः गुणबन्धुर्गुणप्रज्ञो गुणप्राज्ञो गुणालयः गुणदाता गुणप्राणो गुणगोपो गुणाश्रयः
गुणयायी गुणधायी गुणपो गुणपालकः गुणाहृततनुर्गौणो गीर्वाणो गुणगौरवः गुणवत्पूजितपदो गुणवत्प्रीतिदायकः गुणवद्गीतकीर्तिश्च गुणवद्बद्धसौहृदः गुणवद्वरदो नित्यम् गुणवत्प्रतिपालकः गुणवद्गुणसन्तुष्टो गुणवद्रजितस्तवः गुणवद्रक्षणपरो गुणवत्प्रणयप्रियः गुणवच्चक्रसञ्चारो गुणवत्कीर्तिवर्धनः गुणवद्गुणचित्तस्थो गुणवद्गुणरक्षकः गुणवत्पोषणकरो गुणवच्छत्रुसूदनः गुणवत्सिद्धिदाता च गुणवद्गौरवप्रदः गुणवत्प्रवणस्वान्तो गुणवद्गुणभूषणः गुणवत्कुलविद्वेषि गुणनाशकक्षमः गुणिस्तुतगुणो गर्जत्प्रलयाम्बुदनिस्वनः गजो गजपतिर्गर्जर्गजयुद्धविशारदः गजास्यो गजकर्णोऽथ गजराजो गजाननः गजरूपधरो गर्जद्गजयूथोद्धुरध्वनिः गजाधीशो गजाधारो गजासुरजयोद्धुरः गजदन्तो गजवरो गजकुम्भो गजध्वनिः गजमायो गजमयो गजश्रीर्गजगर्जितः गजामयहरो नित्यम् गजपुष्टिप्रदायकः गजोत्पत्तिर्गजत्राता गजहेतुर्गजाधिपः गजमुख्यो गजकुलप्रसरो गजदैत्यः गजनेतुर्गजाध्यक्षो गजसेतुर्गजाकृतिः गजवन्द्यो गजप्राणो गजसेव्यो गजप्रभुः गजमर्तो गजेशानो गजेशो गजपुङ्गवः गजदन्तधरो गुञ्जन्मधुपो गजवेषभृत् गजच्छन्नो गजाग्रस्थो गजयायी गजाजयः गजराड्गजयूथस्थो गजगञ्जकभञ्जकः गर्जितोत्थितदैत्यासुर्गर्जितत्रातविष्टपः गानज्ञो गानकुशलो गानतत्त्वविवेचकः गानश्लाघी गानरसो गानज्ञानपरायणः गानागमज्ञो गानाङ्गो गानप्रवणचेतनः गानकृद्गानचतुरो गानविद्याविशारदः गानध्येयो गानगम्यो गानध्यानपरायणः गानभोर्गानशीलश्च गानशाली गतश्रमः गानविज्ञानसम्पन्नो गानश्रवणलालसः गानायत्तो गानमया गानप्रणयवान् सदा गानध्याता गानबुद्धिर्गानोत्सुकमनाः पुनः गानोत्सुको गानभूमिर्गानसीमा गणोज्ज्वलः गानाङ्गज्ञानवान् गानमानवान् गानपेशलः गानवत्प्रणयो गानसमुद्रो गानभूषणः गानसिन्धुर्गानवरो गानप्राणो गणाश्रयः गानैकभोर्गानहृष्टो गानचक्षुर्गणैकदृक् गानमत्तो गानरुचिर्गानविद्गानवित्रयः गानान्तरात्मा गानाढ्यो गानभ्राजत्सभाः गानमाया गानधरो गानविद्याविशोधकः गानाहितघ्नो गानेन्द्रो गानलीनो गतिप्रियः गानाधीशो गानलयो गानाधारो गतीश्वरः गानवन्मानदो गानभूतिर्गानैकभूतिमान् गानतानततो गानतानदानविमोहितः गुरुर्गुरोदरश्रेणीर्गुरुतत्त्वार्थदर्शनः गुरुस्तुतो गुरुगुणो गुरुमायो गुरुप्रियः गुरुकीर्तिर्गुरुभुजो गुरुभक्षा गुरुप्रभः गुरुलक्षणसम्पन्नो गुरुद्रोहपराङ्मुखः गुरुविद्यो गुरुप्राणो गुरुबाहुबलोच्छयः गुरुदैत्यप्राणहरो गुरुदैत्यापहारकः गुरुर्गर्वहरो गुह्यप्रवरो गुरुदर्पः गुरुगौरवदायी च गुरुभीक्ष्यपहारकः गुरुशुण्डो गुरुस्कन्धो गुरुजङ्घो गुरुप्रदः गुरुभारो गुरुगलो गुरुश्रीर्गुरुगर्वमत् गुरोरुर्गुरुपीनांसो गुरुप्रणयलालसः गुरुमुख्यो गुरुकुलस्थायी गुरुगुणः सदा गुरुसंशयभेत्ता च गुरुमानप्रदायकः गुरुधर्मसदाराध्यो गुरुधर्मनिकेतनः गुरुदैत्यकुलच्छेत्ता गुरुसैन्यो गुरुद्युतिः गुरुधर्माग्रगण्योऽथ गुरुधर्मदुरन्धरः गरिष्ठो गुरुसन्तापशमनो गुरुपूजितः गुरुधर्मधरो गौरधर्माधारो गदापहः गुरुशास्त्रविचारज्ञो गुरुशास्त्रकृतोद्यमः
गुरुशास्त्रार्थनिलयो गुरुशास्त्रालयः सदा गुरुमन्त्रो गुरुश्रेष्ठो गुरुमन्त्रफलप्रदः गुरुस्त्रीगमनोद्धामप्रायश्चित्तनिवारणः गुरुसंसारसुखदो गुरुसंसारदुःखभित् गुरुश्लाघवरो गौरभानुखण्डावतंसभृत् गुरुप्रसन्नमूर्तिश्च गुरुशापविमोचकः गुरुकान्तिर्गुरुमयो गुरुशासनपालकः गुरुतन्त्रो गुरुप्रज्ञो गुरुभो गुरुदैवतम् गुरुविक्रमसञ्चारो गुरुदृग्गुरुविक्रमः गुरुक्रमो गुरुप्रेष्ठो गुरुपाखण्डखण्डकः गुरुगर्जितसम्पूर्णब्रह्माण्डो गुरुगर्जितः गुरुपुत्रप्रियसखो गुरुपुत्रभयापहाः गुरुपुत्रपरित्राता गुरुपुत्रवरप्रदः गुरुपुत्रार्तिशमनो गुरुपुत्रादिनाशनः गुरुपुत्रप्राणदाता गुरुभक्तिपरायणः गुरुविज्ञानविभवो गौरभानुवरप्रदः गौरभानुस्तुतो गौरभानुत्रासापहारकः गौरभानुप्रियो गौरभानुर्गौरववर्तनः गौरभानुपरित्राता गौरभानुसखः सदा गौरभानुप्रभुर्गौरभानुभीतिप्रणाशनः गौरी तेजः समुत्पन्नो गौरी हृदयनन्दनः गौरीस्तनन्धयो गौरी मनोवाञ्छितसिद्धिकृत गौरो गौरगुणो गौरप्रकाशो गौरभैरवः गौरीशनन्दनो गौरी प्रियपुत्रो गदाधरः गौरी वरप्रदो गौरी प्रणयो गौरसच्छविः गौरी गणेश्वरो गौरी प्रवणो गौरभावशः गौरात्मा गौरकीर्तिश्च गौरभावो गरिष्ठदृक् गौतमो गौतमीनाथो गौतमी प्राणवल्लभः गौतमाभीष्टवरदो गौतमाभयदायकः गौतमप्रणयप्रह्वो गौतमाश्रमदुःखः गौतमीतीरसञ्चारी गौतमीतीर्थनायकः गौतमापत्परिहारो गौतमाधिविनाशनः गोपतिर्गोधनो गोपो गोपालप्रियदर्शनः गोपालो गोगणाधीशो गोकश्वलनिवर्तकः गोसहस्रो गोपवरो गोपगोपीसुखावहः गोवर्धनो गोपगोपो गोपो गोकुलवर्धनः गोचरो गोचराध्यक्षो गोचरप्रीतिवृद्धिकृत् गोमी गोगष्टसन्त्राता गोसन्तापविवर्तकः गोष्ठो गोष्ठाश्रयो गोष्ठपतिर्गोधनवर्धनः गोष्ठप्रियो गोष्ठमयो गोष्ठामयनिवर्तकः गोलोको गोलको गोभृद्गोभर्ता गोसुखावहः गोधुग्गोधुद्गणप्रेष्ठो गोदोग्धा गोमयप्रियः गोत्रम् गोत्रपतिर्गोत्रप्रभुर्गोत्रभयापहः गोत्रवृद्धिकरो गोत्रप्रियो गोत्रार्तिनाशनः गोत्रोद्धारवरो गोत्रप्रवरो गोत्रदैवतम् गोत्रविख्यातनामा च गोत्री गोत्रप्रपालकः गोत्रसेतुर्गोत्रकेतुर्गोत्रहेतुर्गतक्लमः गोत्रत्राणकरो गोत्रपतिर्गोत्रेश पूजतः गोत्रभिद्गोत्रभित्राता गोत्रभिद्वरदायकः गोत्रभित्पूजितपदो गोत्रभिच्छत्रुसूदनः गोत्रभिद्गोपदो नित्यम् गोत्रभिद्गोत्रपालकः गोत्रभिद्गीतचरितो गोत्रभिद्राज्यरक्षकः गोत्रभिद्ययदायी च गोत्रभित्प्रणयः सदा गोत्रभिद्भयसम्भेत्ता गोत्रभिन्मानदायकः गोत्रभिद्गोपवरो गोत्रभित्सैन्यनायकः गोत्राधिपप्रियो गोत्रपुत्री पुत्रो गिरिप्रियः ग्रन्थज्ञो ग्रन्थकृद्ग्रन्थग्रन्थिभिर्ग्रन्थविघ्नः ग्रन्थादिर्ग्रन्थसञ्चारो ग्रन्थश्रवणलोलुपः ग्रन्थादिनक्रियो ग्रन्थप्रियो ग्रन्थार्थतत्त्ववित् ग्रन्थसंशयसञ्छेदे ग्रन्थभक्ताग्रहाग्रणीः ग्रन्थगीतगुणो ग्रन्थगीतो ग्रन्थादिपूजितः ग्रन्थारम्भस्तुतो ग्रन्थग्राहि ग्रन्थार्थपारधृक् ग्रन्थदृग्ग्रन्थविज्ञानो ग्रन्थसन्दर्भशोधकः ग्रन्थकृत्पूजितो ग्रन्थकरो ग्रन्थपरायणः ग्रन्थपारायणवरो ग्रन्थसन्देहभञ्जकः ग्रन्थकृद्वरदाता च ग्रन्थकृद्वन्दितः सदा ग्रन्थानुरक्तो ग्रन्थज्ञो ग्रन्थानुग्रहदायकः ग्रन्थान्तरात्मा ग्रन्थार्थपण्डितो ग्रन्थसौहृदः ग्रन्थपारङ्गतो ग्रन्थगुणविद्ग्रन्थविग्रहः ग्रन्थसेतुर्ग्रन्थहेतुर्ग्रन्थहेतुर्ग्रहाग्रहः ग्रन्थपूज्यो ग्रन्थगेयो ग्रन्थग्रन्थनलालसः
ग्रन्थभूमिर्ग्रह श्रेष्ठो ग्रहकेतुर्ग्रहाश्रयः ग्रन्थकारो ग्रन्थकारमान्यो ग्रन्थप्रसादकः ग्रन्थश्रमज्ञो ग्रन्थाङ्गो ग्रन्थभ्रमनिवारकः ग्रन्थप्रवण सर्वाङ्गो ग्रन्थप्रणयतत्परः गीतम् गीतगुणो गीतकीर्तिर्गीतविशारदः गीतस्थितयशा गीतप्रणयो गीतचञ्चुरः गीतप्रसन्नो गीतात्मा गीतलोलो गीतस्पृहः गीताश्रयो गीतमयो गीततत्त्वार्थकोविदः गीतसंशयसञ्छेत्ता गीतसङ्गीतशासनः गीतार्थज्ञो गीततत्त्वो गीतातत्त्वम् गीताश्रयः गीतासारोध गीतकृत् गीताकृद्विघ्ननाशनः गीताशक्तो गीतलीनो गीताविगतसञ्ज्वरः गीतैक्यवृद्गीतभूतिर्गीतप्रीतो गतालसः गीतवाद्यपटुर्गीतप्रभुर्गीतार्थतत्त्ववित् गीतो गीतविवेकज्ञो गीताप्रवणचेतनः गीतभीर्गीतविद्वेषो गीतसंसारबन्धनः गतमायो गतत्रासो गतदुःखो गतज्वरः गतासुहृद्गतज्ञानो गतदुष्टाशयो गतः गतार्तिर्गतसङ्कल्पो गतदुष्टविचेष्टितः गतहङ्कारसञ्चारो गतदर्पो गताहितः गतविघ्नो गतभयो गतनिवारकः गतव्यथो गतापायो गतदोषो गतेः परः गतसर्वविकारोऽथ गतरञ्जितकुञ्जरः गतकम्पितभूपृष्ठो गतरुग्गतकल्मषः गतदैन्यो गतस्तैन्यो गतमानो गतश्रमः गतक्रोधो गतग्लानिर्गतम्लानो गतभ्रमः गतभावो गतभवो गततत्त्वार्थसंशयः गयासुरशिरश्चेत्ता गयासुरवरप्रदः गयावासो गयानाथो गयावासि नमस्कृतः गयातीर्थफलाध्यक्षो गयायात्राफलप्रदः गयामयो गयाक्षेत्रम् गयाक्षेत्रनिवासकृत् गयावासिस्थितो गायन्मधुव्रतलसत्कटः गायको गायकवरो गायकेष्टफलप्रदः गायकप्रणयी गाता गायकाभयदायकः गायकप्रणवस्वान्तो गायकप्रथमः सदा गायकोद्गीतसम्प्रीतो गायकोत्कटविघ्नः गानगेयो गायकेशो गायकान्तरसञ्चरः गायकप्रियदशश्वद्गायकाधीनविग्रहः गेयो गेयगुणो गेयचरितो गेयतत्त्ववित् गायकत्रासः ग्रन्थो ग्रन्थतत्त्वविवेचकः गाढानुरागो गाढाङ्गो गाढगङ्गाजलोन्वहम् गाढापगाढजलधिर्गाढप्रज्ञो गतामयः गाढप्रत्यर्थिसैन्योऽथ गाढानुग्रहतत्परः गाढाश्लेषरसाधिज्ञो गाढनिर्वृत्तिसाधकः गङ्गाधरेष्टवरदो गङ्गाधरभयावहः गङ्गाधरगुरुर्गङ्गाधरध्यातपरस्वरा गङ्गाधरस्तुतो गङ्गाधराराध्यो गतस्मयः गङ्गाधरप्रियो गङ्गाधरो गङ्गाम्बुसुन्दरः गङ्गाजलरसासारचतुरो गङ्गतीर्थयः गङ्गाजलप्रणयवान् गङ्गातीरविहारकृत् गङ्गाप्रियो गङ्गाजलावगाहनपरः सदा गन्धमादनसंवासो गन्धमादनकेलिकृत् गन्धानुलिप्तसर्वाङ्गो गन्धलुब्धमधुव्रतः गन्धो गन्धर्वराजोऽथ गन्धर्वप्रियगुरुः सदा गन्धर्वविद्यातत्त्वज्ञो गन्धर्वप्रीतिवर्धनः गकारबीजनिलयो गकारो गर्विगर्वमत् गन्धर्वगणसंसेव्यो गन्धर्ववरदायकः गन्धर्वो गन्धमातङ्गो गन्धर्वकुलदैवतम् गन्धर्वगर्वसञ्चेत्ता गन्धर्ववरदर्पः गन्धर्वप्रवणस्वान्तो गन्धर्वगणसंस्तुतः गन्धर्वार्चितपादाब्जो गन्धर्वभयहारकः गन्धर्वाभयदशश्वद्गन्धर्वप्रतिपालकः गन्धर्वगीतचरितो गन्धर्वप्रणयोत्सुकः गन्धर्वगानश्रवणप्रणये गर्वभञ्जनः गन्धर्वत्राणसन्नद्धो गन्धर्वसमरक्षमः गन्धर्वस्त्रीभिराराध्यो गानम् गानपटुः सदा गच्छो गच्छपतिर्गच्छ नायको गच्छ गर्वः गच्छ राजोऽथ गच्छेशो गच्छ राजनमस्कृतः गच्छ प्रियो गच्छ गुरुर्गच्छ त्राणकृतोद्यमः गच्छ प्रभुर्गच्छ जरो गच्छ प्रियकृतोद्यमः गच्छ गीतगुणो गच्छ मर्यादा प्रतिपालकः गच्छ धाता गच्छ भर्ता गच्छ वन्द्यो गुरोर्गुरुः गृत्सो गृत्समदो गृत्समदाभीष्टवरप्रदः गीर्वाणगीतचरितो गीर्वाणगणसेवितः गीर्वाणवरदाता च गीर्वाणभयनाशकृत्
गीर्वाणगुणसंवीतो गीर्वाणारातिसूदनः गीर्वाणधाम गीर्वाणगोप्ता गीर्वाणगर्वहृत् गीर्वाणार्तिहरो नित्यम् गीर्वाणवरदायकः गीर्वाणशरणम् गीतनामा गीर्वाणसुन्दरः गीर्वाणप्राणदो गन्ता गीर्वाणानेकरक्षकः गुहेहापूरको गन्धमत्तो गीर्वाणपुष्टितः गीर्वाणप्रयुधत्राता गीतगोत्रो गताहितः गीर्वाणसेवितपदो गीर्वाणप्रथितो गणन् गीर्वाणगोत्रप्रबलो गीर्वाणफलदायकः गीर्वाणप्रियकर्ता च गीर्वाणागमसारवित् गीर्वाणागमसम्पत्तिर्गीर्वाणव्यसनापहः गीर्वाणप्रणयो गीतग्रहणोत्सुकमानसः गीर्वाणभ्रमसम्भेत्ता गीर्वाणो गुरुपूजितः ग्रहो ग्रहपतिर्ग्राहो ग्रहपीडाप्रणाशनः ग्रहस्तुतो ग्रहाध्यक्षो ग्रहेशो ग्रहदैवतम् ग्रहकृद्ग्रहभर्ता च ग्रहेशानो ग्रहेश्वरः ग्रहाराध्यो ग्रहत्राता ग्रहगोप्ता ग्रहोत्कटः ग्रहगीतगुणो ग्रन्थप्रणेता ग्रहवन्दितः गवी गवीश्वरो गर्वे गर्विष्ठो गर्विगर्वः गवाम् प्रियो गवान्नाथो गवेशानो गवाम् पतिः गव्यप्रियो गवान् गोप्ता गविसम्पत्तिसाधकः गविरक्षणसन्नद्धो गवाम् भयहरः क्षणात् गवी गर्वहरो गोदो गोप्रदो गोजयप्रदः गजायुतबलो गण्डगुञ्जन्मत्तमधुव्रतः गण्डस्थलरसद्दानमिलन्मत्ताळिपण्डितः गुडो गुडप्रियो गण्डगलद्दानो गुडाशनः गुडाकेशो गुडाकेशसहायो गुडलड्डुभुक् गुडभुग्गण्यो गुडाकेशवरप्रदः गुडाकेशार्चितपदो गुडाकेशसखः सदा गदाधरार्चितपदो गदाधरवरप्रदः गदायुधो गदापाणिर्गदायुद्धविशारदः गदः गददर्पघ्नो गदगर्वप्रणाशनः गदग्रस्तत्परित्राता गदाडम्बरखण्डकः गुहो गुहाग्रजो गुप्तो गुहशायी गुहाशयः गुहप्रीतिकरो गूढो गूढगुल्फो गुणैकदृक् गीर्धेष्वतिर्गिरीशानो गीर्देवी गीतसद्गुणः गीर्देवो गीस्त्रियो गीर्भूर्गीरात्मा गीष्टियङ्करः गीर्भूमिर्गीरसज्ञोऽथ गीर्प्रसन्नो गिरीश्वरः गिरीशजो गिरौषाये गिरिराजसुखावहः गिरिराजार्चितपदो गिरिराजनमस्कृतः गिरिराजगुहाविष्टो गिरिराजाभयप्रदः गिरिराजेष्टवरदो गिरिराजप्रपालकः गिरिराजसुतासोनुर्गिरिराजजयप्रदः गिरिव्रजवरस्थाये गिरिप्रजचरः सदा गर्गो गर्गप्रियो गर्गदेवो गर्गनमस्कृतः गर्गभीतिहरो गर्गवरदो गर्गसंस्तुतः गर्गगीतप्रसन्नात्मा गर्गानन्दकरः सदा गर्गप्रियो गर्गमानप्रदो गर्गारिभञ्जकः गर्गवर्गपरित्राता गर्गसिद्धिप्रदायकः गर्गग्लानिहरो गर्गभ्रमहृदयसङ्गतः गर्गाचार्यो गर्गमुनिर्गर्गसम्मानभाजनः गम्भीरो गणितप्रज्ञो गणितागमसारवित् गणको गणकश्लाघ्यो गणकप्रणयोत्सुकः गणकप्रवणस्वान्तो गणितो गणितागमः गद्यम् गद्यमयो गद्यपद्यविद्याविशारदः गललग्नमहानागो गलधर्चिर्गलन्मदः गलत्कुष्टिव्यधाहन्ता गलत्कुष्ठिसुखप्रदः गम्भीरनाभिर्गम्भीरस्वरो गम्भीरलोचनः गम्भीरगुणसम्पन्नो गम्भीरगतिशोभनः गर्भप्रदो गर्भरोक्षो गर्भापद्विनिवारकः गर्गागमनसन्नाशो गर्भदो गर्भशोकमत् गर्भत्राता गर्भगोप्ता गर्भपुष्टिकरः सदा गर्भश्रयो गर्भमयो गर्भाभयनिवारकः गर्भाधारो गर्भधरो गर्भसन्तोषसाधकः गर्भगौरवसन्धानसाधनम् गर्भवर्गहृत् गर्गीयान् गर्वमद्गर्वमर्दे गर्गकमर्दकः गर्गसन्तापशमनो गुरुराज्यसुखप्रदः नाम्नाम् सहस्रमुदितम् महद्गणपतेरिदम् यकारादिजगद्वन्द्यम् गोपनीयम् प्रयत्नतः।